ओम तस्य
Abhidha Jarayitre Nama
दिप्वा या अग्रे मधु मे दिप्वा मूले मधुलकम् ममेदह प्रतावसो मम चित्तमुपायसि मधु मन्मे निक्रमणम् मधु मन्मे परायणम् वाचा वदामि मधु मद्भूयासं मधु सन्दृशः मधु रश्मि मधु चरु मधु गान मधु मत्तरः मामित्यलत्वं वनासा खां मधु मतिमिव परित्वा परितत्मुने क्षुणा गाम विद्विषे यथा मां कामिन्यसो यथा मन्नापगासः स्तुता मया वरदा वेद माता प्रचोदयन्तां पापमानि द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रवेणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम् यस्मात् कोसादुदभ रामवेदं तस्मिन्नन्तर्भगद्म एनम् ॐ शान्ति ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्य मधुसूदनाम् सर्वभूतस्तमेकं नारायणम् कारणरूपमकारपरं ब्रह्म एतदर्पशिरो यो दीदे प्रातरति यानो रात्रिकृतं पापं नाशयति सायमदे यानो दिवसकृतं पापं नाशयति मार्ग्यन्त्यनमार्जित्यादिमुखोति यानः पञ्चपादकोपपादकात्रपुच्यते सर्ववेदमानायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति एवं वेद इत्युपनिषत् सामयाचारिकान् धर्मान् व्याख्यास्यामः कर्मज्ञप्रमाणं वेदाश्च चत्वारो गुणा ब्राह्मण क्षत्रिय वैश्यशूद्राः तेषां पूर्वपूर्वो जन्मदश्रेया तस्मै भगवते वासुदेवाय साक्षिणे तस्मै भगवते वासुदेवाय साक्षिणे इन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे नमस्तस्मै शुकाय ब्रह्मरूपिणे चरणारविन्द प्रेम प्रकर्षामधि मात्मबन्धम् चरणारविन्द प्रेम प्रकर्षामधि मात्मबन्धम् नाथमुनिं विलोक्य प्रसीद मत्कृतमचिन्तयित्वा
यदि परमपुरुषाय तन्मुक्त ईश्वर्यं तर्हि तस्य स्वतन्त्रत्वेन तत्संकल्पात् मुक्तस्य पुनरावृत्तिदं वा अशङ्का इत्यत्राह ओमनावृत्तिशब्दात् अनावृत्तिशब्दात् ओमनावृत्तिशब्दात् अनावृत्तिशब्दात् यथा निखिलहेय प्रत्यरीककल्याणैकदानो जगज्जन्मादिकारणम् समस्तवस्तुविलक्षणः सर्वज्ञः सत्यसङ्कल्पः आश्रितवात्सल्यैकजलतिः परमकारुणिको निरस्तसमाध्यधिकसम्भावनः परब्रह्माभिधानः परमपुरुषोऽस्तीति शब्दादवगम्यते एवम् अहरहरनुष्ठीयमानवर्णाश्रमधर्मानुगृहीत तदुपासनरूपसमाराधनप्रीतः उपासीनान् अनादिकालप्रवृत्तानन्तदुस्तरकर्मसञ्चयरूप अविद्यामिति वर्त्य स्वयाथात्म्य अनुभवरूप अणवधिकाध्ययानन्दम् प्राप्य पुनर्न आवर्तयीत्रमि शब्दादेव अवगम्यते शब्दश्च सकलयेयं वर्तयन् यावदायुषं ब्रह्मलोकमनुसंव्यते न च पदावर्तते न च पदावर्तते इत्यादिवः तथा च भगवता स्वयमेवोक्तम् मावुपेत्य पुनर्जन्मदुःखालयव शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिम् परमाङ्गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मावुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते इति न च उच्छिन्नकर्मबन्धस्य असङ्कुचितज्ञानस्य परब्रह्माणुभवैक्यस्वभावस्य तदेकप्रियस्य अनवधिकाध्यानन्दम् ब्रह्म अनुभवतो अन्यादेका तदर्थारम्भासम्भवा पुनरावृत्तिशङ्का न च परमपुरुषः सत्यसङ्कल्पः अत्यन्तप्रियम् ज्ञानिनम् लब्ध्वा कदाचित् आवर्तयिष्यति स एवम् आह प्रियो हि ज्ञानिनोऽत्यर्थम् अहम् स च मम प्रियः उदारा सर्व एवैते ज्ञानीत्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमान् गतिम् बहूनाम् जन्मनामन्त्रे ज्ञानवान्नाम् प्रपद्यते वासुदेवः सर्वमिति स महात्मा सदुर्लभः इति सूत्राभ्यास शास्त्रपरिसमाप्तिम् ज्योतेति सर्वम् समञ्जसम् प्रज्ञातम् मिल्लमल्लि परिमलमिलित प्राज्ञ सेवा समुद्यत् शुद्धालोकोज्ज्वलम् माम् श्रुतिपरिषदुपस्कारि सौभाग्यवद्भिः प्रणवमहिमवत्पाञ्चजन्यक्रमेण स्वाद्भातम् रङ्गनादत्वयमिति मुखरी कृत्य सम्बोधते प्रज्ञातम् मिल्लमल्लि परिमलमिलित प्राज्ञ सेवा समुद्यत् शुद्धालोकोज्ज्वलम् माम् श्रुतिपरिषदुपस्कारि सौभाग्यवद्भिः प्रणवमहिमवत्पाञ्चजन्यक्रमेण स्वाध्मानम् रङ्गनाथ स्वयमिति मुखरीकृत्य सम्मोदने स्वाराशव्यप्रभूतात् उपनिषदमृतो धन्वतः सारभूतम् निर्मत्य दत्तसूत्रैरभिदत निगमाचार्य नामा मुनीन्द्रः प्रभूतादुपनिषदमृतो धन्वतः सारभूतम् निर्मत्य दत्तसूत्रैरभिदत निगमाचार्य नामा मुनीन्द्रः त्रयोगेश्वरः कृष्णस्य उच्चापदरूपेण अवस्थितस्य चेतनस्य अचेतनस्य च वस्तुनः ये ये स्वभावयोगाः तेषाम् सर्वेषाम् योगानाम् ईश्वरः स्वसङ्कल्पा यत्तस्येतरसमस्तस्वरूपस्थितिप्रवृत्तिभेदः कृष्णः वसुदेवसूनुः यत्र च पार्थो धनुर्धरः तद्वितश्वसुपुत्रः तत्पदत्वम् दैकाश्रयः तस्य तत्र श्रीविजयो भूति नीतिश्च ध्रुवा निश्चला इति मतिर्ममेति निर्मृष्टम् यदि सार्वभौमवचसा माव्यत्यभिर्यौवनम् निर्धूतेतरपारतन्त्र्यनिरया नीता सुखम् वा सराः सार्वभौमवचसा माव्यत्यभिर्यौवनम् निर्धूतेतरपारतन्त्र्य निरया नीता सुखम् वा सराः
शेषायुष्य विशेषितं पतिदया दीक्षा उदीक्षामहे महस्य त्रयसारोऽयं वेङ्कटेश विपश्चिता धर्मदं पतिभ्यां सम्मतः समनुज्ञता रहस्य त्रयसारोऽयं वेङ्कटेश विपश्चिता धर्मदं पतिभ्यां सम्मतः समनुज्ञता राजसूक्तिः जयति मुकुन्दस्य पादुकायुगले अमञ्जयन्तो जयन्ति मुनिसंहिता राजसूक्तिः जयति मुकुन्दस्य पादुकायुगले अमञ्जयन्तो जयन्ति मुनिसंहिता श्रीरङ्गप्रत्येह चरणत्राणशेखर गमनिका क्वापिले क्वापिले नाक्षीणा खानादवाणी द्रुहित हरगर सौरभं नारभन्द जगद्गुरुवरं गौरवात् दूरवादम् काशङ्का शङ्करादेर्भजति गमनिका क्वापिले क्वापिले न क्षीणा कानादवाणी द्रुहिण हरगिर सौरभं नारभन्द जगद्गुरुमदं गौरवाद्गौरवाद्रं काशङ्का शङ्करादेर्भजति ुदाचार शिष्ये जना भक्तिहीना यतीन्द्रा प्रिया स्युः प्रिया विष्णुकारुण्यदूराम्बुदाचार शिष्ये जना भक्तिहीना यतीन्द्रा प्रिया स्युः यतीन्द्रा प्रिया विष्णुकारुण्यदूराक्षा साधना यावतीर्न कुमति कलिविलासद्वान्त सिद्धां सुजालौ वेदचूडा गुरौ मे साधना यावतीर्न कुमति कलिविलासद्वान्त सिद्धां सुजाल कर्णाब्दौ वेदचूडा गुरौ मे Yeah.
Yeah.
Oh.
ولكن
سندار
ಸಂಭಾವನಾ ಚರಣ ಚರಣ ಲೋಕೇಶ್ವರಾಂದ ದೋಷಿ
Yeah.
ಅವಳು ತಾಪ
ولكن هناك اشياء اخرى